मेघसमप्रभा त्रिनयना वेतालकण्ठस्थिता खड्गं खेडकपालदारिगशिरकृत्वा कराग्रेषु च भूतप्रेतपिशाच मुण्डस्रजालं कृता वन्दे दुष्टमसूरिकादिविपदा संहारिणीमिश्व ॐ भद्रकाळ्यै नमः ॐ रुद्रसुतायै नमः ॐ भवान्यै नमः ॐ भवनाशिन्यै नमः ॐ शभोर्नयनसम्भूतायै नमः ॐ शिवात्मानन्दकारिण्यै नमः ॐ काळ्यै नमः ॐ कराळवदनाय नमः ॐ दंष्ट्रोग्रभ्रूकुडीमुखाय नमः ॐ चामुण्डायै नमः ॐ चण्डिकायै नमः ॐ चण्डै नमः ॐ चण्डमुण्डनिषूदिन्यै नमः ॐ रक्ताङ्ग्यै नमः रक्तनयनायै नमः ॐ रक्ताम्बरविराजितायै नमः ॐ रक्तबीजवधोद्युक्तायै नमः ॐभूमिनिवासिन्यै नमः ॐ गजचर्माम्बरधरायै नमः ॐ भिन्नाञ्जनसमप्रभायै नमः ॐ भक्तप्रियायै नमः ॐ भक्तवश्यायै नमः ॐ भक्तानामभयङ्कर्यै नमः ॐ भैरव्यै नमः ॐ भैरवाराध्याय नमः ॐ महाभैरवपूजितायै नमः ॐ ज्वालामुख्यै नमः ॐ खोररूपायै नमः ॐ सर्वलोकभयङ्कर्यै नमः ॐ मणिमञ्जीरनिनदायै नमः ॐ किङ्किणिजालभूषितायै नमः ॐ भीन्द्रकुण्डलधरायै नमः ॐ कुम्भीकुम्भस्तनद्वयायै नमः ॐ ननारत्नविचित्राङ्ग्यै नमः ॐ विद्वित्पुञ्जसमप्रभायै नमः ॐ खोराट्टहासनिनदायै नमः मन्दहासायै नमः ॐ असिधारिण्यै नमः ईश्वर्यै नमः ॐ पुण्यभरिदायै नमः ॐ सर्वशक्तिस्वरूपिण्यै नमः ॐक्तेश्वर्यै नमः ॐ महाकाल्यै नमः ॐ सप्त मातृगणाधिपायै नमः ॐ करुणालोलहृदयायै नमः ॐ कारुण्यामृतवर्षिण्यै नमः ॐ कपालशूलचर्मासिपाशाङ्कुशहलायुधायै नमः ॐ हरक्रोधानलज्ज्वालायै नमः ॐ महारौद्रारिभीषणायै नमः ॐ शिवप्रियसुदायै नमः ॐ सर्वायै नमः ॐ सर्वलोकेश्वरेश्वर्यै नमः ॐ नीलाम्भोदनिभाभोगकबरीभारशोभितायै नमः ॐ हलाहलोद्भवायै नमः ॐ सर्वसुभगायै नमः ॐ हरगण्यगायै नमः ॐ धरासुरै सेव्यायै नमः ॐ सिद्धगन्धर्वसेवितायै नमः ॐ प्रत्यङ्गिद्यै नमः ॐ नमः ॐ भूतज्ञै नमः ॐ भिन्नभैरव्यै नमः ॐ नित्यानन्दकर्यै नमः ॐ नित्यायै नमः ॐ नित्यादेव्यै नमः ॐ हैमवत्यै नमः ॐ शुभायै नमः ॐ कालाग्निरुद्रतनयायै नमः ॐ कालरात्रिभयङ्कर्यै नमः ओ महाप्रलयगम्भीराय नमः ओ महारण्यनिवासिन्यै नमः ॐ ज्ञानविद्यायै नमः ॐ ज्ञानपराय नमः ॐ ज्ञानसम्पत्प्रदायिन्यै नमः ॐ वेतालशिखिरारूढायै नमः ॐ महाबलपराक्रमायै नमः ॐ कष्टदुष्टवधोद्युक्तायै नमः ॐ शिष्टपालनतल्परायै नमः ॐ सर्वमायाप्रशमन्यै नमः ॐ चित्तविभ्रमहारिण्यै नमः ॐ सर्वमन्त्रमय्यै नमः ॐ त्रे नमः ॐ सर्वन्द्रस्वरूपिण्यै नमः ॐ महापानमदोन्मत्तायै नमः ॐ मन्दहासविलासिन्यै नमः ॐ श्मशाननृत्तनिलयायै नमः ॐ भूतप्रथमनायिकायै नमः ॐ हृङ्गार्यै नमः ॐ लोकजनन्यै नमः ॐ महामायायै नमः ॐ हरिप्रियायै नमः ॐ सन्ध्यार्ककोटिसदृश्यायै नमः ॐ संसारभयनाशिन्यै नमः ॐ सर्वसाम्राज्यफलदायै नमः सर्वशत्रुविनाशिन्यै नमः ॐ हृदयाम्बुजमध्यस्थाय नमः ॐ हृदयग्रन्थिविभेदिन्यै नमः ॐ क्षिप्रसादहृदयाय नमः ॐ क्षेत्रपालसमाश्रयायै नमः ॐ सर्वबाधाप्रशमन्यै नमः ॐ सर्वरोगविनाशिन्यै नमः ॐ शङ्करस्याङ्गमारुढायै नमः ॐ शङ्करसहितङ्गर्यै नमः ॐ सूर्येन्दुवग्निनयनाय नमः ॐ सर्वज्ञायै नमः ॐ सर्वमङ्गलायै नमः ॐ अचिरूपमहिमाय नमः ॐ अनन्दानन्दविग्रहाय नमः ॐ भद्रकाल्ये नमः ॐ भद्रकाल्ये नमः ॐ भद्रकाल्ये नमः